येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्गुणैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। वैयाकरण सिद्धांत कौमुदी विषये भवन्तः जानन्ति। वैयाकरण सिद्धांत कौमुदी इति कश्चन अष्टाध्यायी सूत्राणां विवरणसम्प्रदायः कौमुदी इत्युच्यते। सिद्धांत कौमुदी इति तत्र पाणिनीयपरम्परायां प्रस्थानद्वयं कौमुदी प्रस्थानमिति अनन्तरं काशिका इति अष्टाध्यायी क्रमेण येषां सूत्राणां विवरणं क्रियते स काशिका। अनन्तरं यत्र रूपसिद्धि अनुसारं व्युत्पत्ति अनुसारं सूत्राणां विवरणं क्रियते तत् कौमुदी इति उच्यते। भट्टोजीदीक्षितेन विरचितः एषः ग्रन्थः अत्यन्त प्रचलितः ग्रन्थः। वस्तुतः अहं तस्य चतुर्थे भागे अस्माकम् इदानीं वर्गः, तेन कारणेन पुस्तकग्रन्थविषये मम अधिकविवरणस्य आवश्यकता नास्ति। तत्र धातोः इत्यधिकारः धातुसम्बन्धी विषयः एषः। बहवः अत्र ये उपस्थिताः भवन्ति ते सर्वे वस्तुतः कदाचित् व्याकरणछात्राः न भवन्ति इति कृत्वा अहं तत्र कृतन्तप्रकरणविषये इदानीम् अद्यैव सिद्धान्तकौमुद्याः आरम्भः मया न क्रियते। अद्य अत्र किञ्चित् अहम् एवं पश्यामि, कृतन्त शब्दानां विषये अहं किञ्चित् प्रतिपादयामि, किञ्चित् अनन्तरं दर्शयामि तान् शब्दान्। तेन शब्दानां स्वरूपविषये भवतां किञ्चित् ज्ञानं भवेत्, तेन अग्रे गन्तुम् अस्माकं किञ्चित् सारल्यं भवेत्। तदर्थम् अनन्तरं सूत्राणाम् अत्र वस्तुतः पाठनस्य सम्प्रदायः प्रतिसूत्रमस्ति। तदर्थम् तत्र टेक्स्ट् PDF तदपि भवतां पुस्तक तत्र भवतां गणे स्थापितमस्ति। तदाधारेणैव अस्माकं पाठनं भवति, पुस्तकाधारेणैव। परन्तु आरम्भदिने इदानीं किञ्चित् अभ्यास विषयप्रवेशाय अहं किञ्चित् सामान्यान् विषयान् तत्रत्य रूपाणां विषये किञ्चित् प्रतिपादयामि। तत्र भवन्तः जानन्ति, यदा वयं जानीमः तत्र यदा भाषायां पञ्चवृत्तयः सन्ति। तत्र एवमस्ति, तत्र एका वृत्तिः अस्ति कृतवृत्ति इति उच्यते। तत्र तद्धितवृत्तिरपि अस्ति, समासः अपि अस्ति, तदनन्तरं सनाद्यन्त इत्यादि तिङ्कृतद्धितसमाससनाद्यन्ताः इति तत्र भवन्ति। तत्र कृतन्तप्रकरणम् इति एकः विषयः। तत्र कृत्प्रत्ययाः इति प्रत्ययाः भवन्ति। तेषां रूपाणि तत् कथं भवति, तेषां किञ्चित् परिचयः इदानीम् आरम्भे अहं दर्शयामि। तदनन्तरं वयं पुस्तकं प्रति गच्छामः। तद् इदानीम् अहं किञ्चित् स्क्रीन् शेर् करिष्यामि। किञ्चित् भवन्तः स्क्रीन् द्रष्टुं शक्नुवन्ति इति मन्ये। तत्र कृतन्तप्रकरणं यदा तत्र सामान्यविवरणम् इति अस्ति, तत्र रूपाणां विषये किञ्चित् अनन्तरम् एतस्य आरम्भे प्रतिपादयामि। पश्यतु, वयं जानीमः भाषायाः एवं यदि वयं भाषाम् एकवारं पश्यामः तर्हि तत्र मूलतः वर्णाः भवन्ति, तदनन्तरं पदानि भवन्ति, तदनन्तरं वाक्यं भवति इति क्रमशः भाषायाः अध्ययनसम्प्रदायः। वर्णाः भवन्ति, यदा कापि भाषा भवतु तस्य मूलविषयः अथवा मूल यूनिट् इति वयं वदामः, मूलघटकः नाम वर्णाः भवन्ति। वर्णाः तदनन्तरं पुनः
तद् अग्रिम यूनिट् भवति, तस्य पदानि भवन्ति। तदनन्तरं पुनः अग्रे विषयः भवति वाक्यम् इति भवति। या कापि भाषा भवतु तत्र एतत्तु समानमस्ति सर्वत्र। तर्हि तदर्थमस्ति नियमाः अपि सन्ति। यदा वर्णानां विषये, वर्णयोजनविषये, तस्मिन् विषये यदा सन्धिः इति नियमः भवति, सन्धिनियमाः भवन्ति, तत्र सन्धि इति विषयः भवति। तदनन्तरं पुनः वर्णानां योजनेन पदानि भवन्ति, भिन्नभिन्नप्रकाराणां पदानि भवन्ति। तत्र चत्वारि पदानि यदा पदजातानि इति वदन्ति, तत्र नाम आख्यात उपसर्ग निपाताः इति निरुक्तकारेण उच्यते। तत्र मुख्यतः तत्र वयं जानीमः नामरूपाणि भवन्ति, क्रियारूपाणि भवन्ति पदानि इत्यत्र। पदज्ञानं विना वाक्यज्ञानं तु न भवति। तत्तु तदेव तत्र पदज्ञानं विना वाक्यज्ञानम् इति न भवति। कारणं पदानां योजनेन वाक्यं भवति। तर्हि पदसम्बन्धी विषयः एव वस्तुतः व्याकरणशास्त्रे अधिकतया प्रतिपाद्यते। यदा वयं सिद्धान्तकौमुदीं पश्यामः चेत् वयम् आदौ तत्र सन्धिविषयं पश्यामः। सन्धिविषयं दृष्ट्वा तदनन्तरं पुनः बहुशः अजन्तपुल्लिङ्गप्रकरणम्, अजन्तस्त्रीलिङ्गप्रकरणम्, अजन्तनपुंसकलिङ्गप्रकरणम्, हलन्तविषयः इत्यादि सर्वविषयाः तत्र पुनः पदसम्बन्धिविषयाः। तत्र कृदन्तप्रकरणं वा भवतु, तद्धितप्रकरणं वा भवतु, यत्कोऽपि वा भवतु, तत्र कारकप्रकरणं विहाय अन्यत् सर्वं तत्र किं भवति, अन्यत् सर्वं तत्र पदसम्बन्धी विषयाः भवन्ति। तर्हि तत्र पदज्ञानं विना तु वाक्यज्ञानं न भवति। तर्हि वाक्यनिर्माणं कथं भवति, वाक्ये पदानाम् अन्वयः कथं करणीयम् इत्यादि विषये कारकम् इति तत्र प्रतिपाद्यते। तर्हि आहत्य तत्र अभ्यासस्य विषयत्रयं, वर्णविषयः इति सन्धिविषयः, पदसम्बन्धी ज्ञानं, तद् यदा तत् पुल्लिङ्ग स्त्रीलिङ्गादि विवरणेन वा कृदन्त तद्धित समासादि विवरणेन वा तत्सर्वं भवति। तदनन्तरं कारकम् इति विषयः भवति। एवं तत्र पदज्ञाने तु क्रियापदानां विषयः अपि भवति, तत्र तिङन्तरूपाणां विषयः भवति, अन्यविषयाः भवन्ति। तर्हि कामपि भाषां पठितुं तत्रत्य पदानां स्वरूपम् अस्माभिः ज्ञातव्यं भवति। पदानां स्वरूपेण विना तस्य भाषायाः स्वायत्तीकरणम् इति तु न भवति। तदर्थं पदानां यदा तदेव संस्कृतभाषा अपि यदि ज्ञातव्या, तर्हि संस्कृतभाषास्थानि पदानि अस्माभिः अवश्यं ज्ञेयानि इति अस्ति। अर्थात् एतद्विना वयम् अग्रे गन्तुं न शक्नुमः। तस्मादेव आचार्येण पाणिनिना तस्य अष्टाध्याय्यां पदम् इत्यस्य विवरणं दत्तमस्ति। सुप्तिङन्तं पदम् इति। सुप्तिङन्तं पदम् इति। सुपन्तं तिङन्तं च पदसप्तम स्यात् इति। अहं किञ्चित् व्याकरणप्रवेशाय एतस्य विषयस्य विवरणं करोमि। कारणम् अत्र उपस्थितेषु बहवः अहं जानामि तद् तेषामपि व्याकरणस्य तथा केचन अभ्यस्ताः न, तस्मात्। तर्हि सुप्तिङन्तं पदम् इति अस्ति। सुबन्तं तिङन्तं च पदसप्तम्यं स्यात् इति अस्ति। नाम पदं द्विधः। तत्र किमस्ति, एकं तु सुबन्तम्, अपरं तु तिङन्तम् इति तत्र द्विधा भवति। तत्र एतद् भवन्तः जानन्ति, अहं केवलम् एकवारं रिफ्रेश् कर्तुम् एतद् दर्शयामि। तत्र सुप् इति प्रत्ययः तदन्ते यस्य भवति तत् सुबन्तं भवति। तत्र एते प्रत्ययाः तत्र भवन्ति एकैकस्य स्वौजस्, अमौजस्, टाभ्याभ्यस्, ङेभ्याभ्यस्, ङसिभ्याभ्यस्, ङस् ओस् आम्, ङि ओस् सुप् इति एते प्रथमातः आरभ्य सप्तमी पर्यन्तं नामरूपाणां तत्र एते प्रत्ययाः भवन्ति। एतान् प्रत्ययान् योजयित्वा एते प्रत्ययाः इत्युच्यन्ते। एतान् प्रत्ययान् योजयित्वा तत्र किं भवति, शब्दानां तत्र व्युत्पत्तिं कुर्वन्ति। तत्र सुबन्तसिद्धिः इति अस्ति। भिन्नभिन्नप्रकारेण तत्र सुबन्तानां स्वरूपं भवति। तत्र पश्यतु, यदा धातु अस्ति, धातु इति भवन्तः जानन्ति, भ्वादयः धातवः इति उच्यन्ते।
भ्वादयः धातवः भूप्रभृतयः वासदृशाः धातुसंज्ञाः स्युः इति पाणिनेः विवरणं। तत्र भू एध इत्यादि धातवः कृत्प्रत्ययानां स्वरूपम् एवमस्ति। कृत्प्रत्ययः सर्वदा कृत्प्रत्ययः धातोः भवति। तत्र क्रियते तर्हि कृदन्तम् इति वदन्ति। तत्र धातोः यदा कृत्प्रत्ययः क्रियते तदा कृदन्तम् इति तत्र सिद्ध्यति। कृदन्तरूपाणां प्रातिपदिकसंज्ञा भवति। कृदन्तशब्दानां यदा वयं अजन्तपुल्लिङ्गप्रकरणं वयं पश्यामः तत्र प्रातिपदिकसंज्ञा इति अस्ति। प्रातिपदिकसंज्ञा इति अस्ति। प्रातिपदिकसंज्ञा विधायकं सूत्रद्वयं। तत्र अर्थवदधातुरप्रत्यय प्रातिपदिकम् इति एकं सूत्रं, कृत्तद्धितसमासाश्च इति अपरं सूत्रम् इति सूत्रद्वयम् अस्ति। तत्र ये शब्दाः अव्युत्पन्नाः भवन्ति, यानि पदानि अव्युत्पन्नानि यानि ये शब्दाः अव्युत्पन्नाः भवन्ति तेषां यदा अर्थवत्वमस्ति अर्थवदधातुरप्रत्यय प्रातिपदिकम् इति अस्ति। तत्र प्रातिपदिकसंज्ञा विधायक ये व्युत्पन्नशब्दाः भवन्ति तेषां कृते सामान्यतः कृत्तद्धितसमासाश्च इति। तत्र कृदन्त शब्दानां यदा कृत्प्रत्ययाः यदि भवन्ति धातोः तर्हि तस्य प्रातिपदिकसंज्ञा भवति। धातोः कृत्संज्ञाः भवन्ति। पुनः तत्र तद्धितानामपि एवमेवं भवति, प्रातिपदिकसंज्ञा भवति। समासस्यापि प्रातिपदिकसंज्ञा भवति। तदर्थमेव कृदन्ततद्धितसमासाश्च इति तत्र आरम्भे सूत्रमस्ति। तस्मात् कृदन्तस्य प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञा भवति चेदेव तस्य किं भवति, सुप्रत्ययाः भवन्ति। सुप्रत्ययाः भवन्ति, नामरूपस्य ये प्रत्ययाः भवन्ति ते भवन्ति, अन्यथा तु न भवति। कारणं धातोः इति धातु भवति चेत् धातोः इति तत्र तिङ् प्रत्ययाः भवन्ति। तर्हि अत्र कृदन्तस्य प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञा भवति इति कृत्वा तत्र किं भवति, सु औजस् सम् औजस् इत्यादि सुप्रत्ययाः तत्र भवन्ति। प्रातिपदिकात् यदा सुप्रत्ययः क्रियन्ते तदा सुबन्तं सिद्ध्यति। तेन कारणेन तत्र सर्वेपि कृदन्तशब्दाः सुबन्ताः भवन्ति। अर्थात् तस्य प्रयोगः सुबन्तरूपेण भवन्ति। प्रातिपदिकात् यदा सुप्रत्ययः क्रियन्ते तदा सुबन्तं सिद्ध्यति। यदा उदाहरणाय एकः धातुः अस्ति, अहम् उक्तवान् धातोः इत्यधिकारे भवति एषः, अर्थात् सर्वेपि कृत्प्रत्ययाः धातोः भवन्ति, तत्र एकम् उदाहरणाय तत्र पश्यतु। पच इति धातुः तत्र दत्तः अस्ति। पच धातुः, तत्र पच धातोः तत्र नुल् इति एकः प्रत्ययः। एतस्य पूर्णप्रक्रियां वयं सिद्धान्तकौमुदी पठनकाले पठामः। एतत् केवलं परिचयाय एवं कथं तत्र भवति इति दर्शयितुं। तर्हि पच इति तत्र धातुः भवति। तदनन्तरं तत्र नुल् इति एकः प्रत्ययः। तत्र यदा यदा कश्चन नियमः अस्ति, नुल् इति प्रत्ययः भवति तर्हि तत्र वयं जानीमः लकारः तस्य इत्संज्ञा भवति, णकारस्यापि इत्संज्ञा भवति। तत्र वु इति अवशिष्यते। युवोरनाकौ इति एकः नियमः अस्ति, तद्वयं पठामः अग्रे। तेन नियमेन पाचक इति तत्र कृत् शब्दः निष्पद्यते। तत् कृदन्तशब्दः भवति। कृदन्तशब्दः भवति पाचक इति तत्र धातुः कृत् प्रत्ययः। तर्हि पाचक इति भवति। तस्य पुनः कृत्तद्धितसमासाश्च इति सूत्रेण तत्र किं भवति, तस्य प्रातिपदिकसंज्ञा भवति इति तस्य व्युत्पत्तिसम्प्रदायः। पच धातु, धातोः कृत् प्रत्ययः, धातु अनन्तरं कृत् प्रत्ययः यदा भवति तदनन्तरं तस्य प्रातिपदिकसंज्ञा भवति। कृदन्तशब्दानां तत्र किं भवति, प्रातिपदिकसंज्ञा भवति। प्रातिपदिकसंज्ञा भवति इति कृत्वा पुनः तस्मात् तत्र किं भवति, ज्ञाप्रातिपदिकात् इति नियमः अस्ति। तदनुसारं तत्र स्वौजसौट् सौजसौट् चष्टाभ्यां भिस् इत्यादि तत्र सूत्रमस्ति। यदा एतेषु एकैकविभक्ति भवति, यदा प्रथमा एकवचनं वयं सामान्यतः उपलक्षणरूपेण सर्वत्र वयं पश्यामः। यदा पाचक इति शब्दः, पाचकशब्दात् यदा सुप्रत्ययः भवति तर्हि पाचकः इति सुबन्तरूपस्य सिद्धिः भवति। एवं कृदन्तरूपाणां स्वरूपं भवति। तत्र एवं धातुः, कृत्प्रत्ययः, तदनन्तरं प्रातिपदिकं, तदनन्तरं पुनः प्रातिपदिकसंज्ञा भवति चेत् पुनः
तत्र तस्य सुप्रत्ययः तर्हि एवं तस्य स्वरूपं भवति। यदा धातुः अधिकं कृत् इति कृदन्तं, कृदन्तं प्रातिपदिकं, प्रातिपदिकम् अधिकं सु प्रत्ययः तर्हि सुबन्तम् इति भवति। इत्युक्ते कृदन्तशब्दाः सुबन्ताः इति तस्य सारांशः। अर्थात् एते सर्वे सुबन्तशब्दाः भवन्ति इति एतस्य आशयः। तर्हि पश्यामः वयम् एवमेव भवन्तः एतत् केवलं सान्दर्भिकं तत्र आनुषङ्गिकविषयः। यदा एवमेवं तद्धितेपि एवमेवं भवति, तद्धितप्रत्ययानामपि एवमेवं भवति। आनुषङ्गिकः विषयः एतत् अस्माकं मुख्यविषयः नास्ति। यदा तद्धितप्रत्ययाः भवन्ति चेदपि एवमेव भवति, परन्तु तत्र एकः भेदः अस्ति। कृत्प्रत्ययाः तदेव विवरणार्थम् अहम् एतत् दर्शितवान्। कृत्प्रत्ययाः सर्वदा धातोः भवन्ति, परन्तु तद्धितप्रत्ययाः कुतः भवति? प्रातिपदिकात् भवति। तद्धितप्रत्ययाः प्रातिपदिकात् भवति। तत्र प्रातिपदिकं प्लस् तद्धितप्रत्ययः, तदनन्तरं पुनः प्रातिपदिकं भवति। यदा दशरथशब्दः तत्र दत्तः दशरथस्य अपत्यम् इत्यर्थे दशरथशब्दात् इञ् प्रत्ययः भवति। इञ् इति एकः तद्धितप्रत्ययः। इञ् प्रत्ययः कृपया म्यूट् कुर्वन्तु इति मम एकः निवेदनः। यस्य कस्यापि गृहे ध्वनिः अस्ति कृपया म्यूट्। दशरथ इञ् इति भवति चेत् दाशरथी इति रूपं भवति। दाशरथी इति रूपं भवति। दाशरथी इति प्रातिपदिकं भवति। तस्मात् प्रातिपदिकात् पुनः किं भवति? तस्मात् प्रातिपदिकात् सुप्रत्ययः भवति चेत् दाशरथी इति तत्र रूपं भवति। दाशरथी इति तत्र रूपं भवति। तर्हि एवमस्ति। तद् एतयोः द्वयोः मध्ये कः भेदः इति कृतन्तरूपाणाम् अनन्तरं तद्धितान्तरूपाणां मध्ये कः भेदः इति दर्शयितुम् एतं विषयम् उपस्थापितवान्। अर्थात् धातोः कृत्प्रत्ययाः भवन्ति, प्रातिपदिकात् तद्धितप्रत्ययाः भवन्ति। एवं प्रातिपदिकात् पूर्णतद्धितप्रत्ययाः भवन्ति। यदा आनुषङ्गिकरूपेण भवति यः कोऽपि वा भवतु एतद् विहाय तद्धित रूपाणां कथं निष्पत्तिः इति पठितुं शक्नुवन्ति चेत् भवन्तः यदा अस्माकं निरञ्जनेन सह सम्पर्कं करोतु। सः एक यूट्यूब् चानल् भवते ददाति। तत्र पूर्णरूपेण तद्धितप्रकरणस्य 150-140 एपिसोड्स् मध्ये पूर्णतद्धितप्रकरणस्य प्राप्नोति भवन्तः। अस्तु, वयम् अग्रे गच्छामः। तर्हि एतस्य पूर्णविवरणम् एवमस्ति। प्रातिपदिकं तद्धितप्रत्ययः, तद्धितान्तम् एवं प्रातिपदिकं प्लस् तद्धित इति अग्रे गच्छामः। तिङन्तपदम् इति वयम् आरम्भे वयं दृष्टवन्तः। तिङन्तपदम् इति सुबन्तं तिङन्तम् इति उक्तं। तर्हि सुबन्तविषये किञ्चित् उक्तं। तिङन्तपदानां विषये भवन्तः जानन्ति। केवलं पुनस्मरणाय अत्र उपस्थापितमस्ति। तिङ् अन्ते यस्य तत् तिङन्तं क्रियापदानि। तत्र क्रियापदानाम् एवं तत्र धातूनां स्वरूपत्रयमस्ति। तत्र केचन धातवः परस्मैपदिनः भवन्ति, केचन धातवः आत्मनेपदिनः भवन्ति, केचन उभयपदिनः अपि भवन्ति इति। तत्र परस्मैपदानाम् एते प्रत्ययाः तिप्तस्थि इति, सिप्तस्थ इति, मिप्वस्मस् इति। अनन्तरम् आत्मनेपदधातूनां तत्र तिङ् प्रत्ययाः एते त आतां झ थास् आतां त्वम् इट् वहि महिङ् इति। एतत् किमर्थम् अहम् इदानीम् अत्र प्रतिपादयामि इत्युक्ते तत्र अग्रे वयं गच्छामः। तत्र किञ्चित् केचन शब्दाः तत्र सार्वधातुकाः, केचन आर्धधातुकाः इति किञ्चित् पारिभाषिकशब्दाः अग्रे भवन्ति। तस्मिन् सन्दर्भे अस्माभिः एतस्य स्मरणं कर्तव्यं भवति। तदर्थम् एतत् अहम् अत्र उपस्थापयामि। एते प्रत्ययाः तिप्तस्थि, सिप्तस्थ, मिप्वस्मस् इति। तदनन्तरम् आत्मनेपदप्रत्ययाः एते त आतां झ थास् आतां ध्वम् इट् वहि महिङ् इति। तत्र तस्य स्वरूपमपि एकवारं वयं पश्यामः। धातोः यदा तिङ् प्रत्ययः क्रियते तदा तिङन्तं सिद्ध्यति। अत्यन्तं प्राथमिकः विषयः। तिङन्तस्य पदसंज्ञा भवति। तिङन्तस्यापि पदसंज्ञा अस्ति। पदसंज्ञा द्वयोरपि अस्ति। तत्रापि पदसंज्ञा अस्ति। वयं पूर्वमेव दृष्टवन्तः तत्र सुप्तिङन्तं पदम् इति।
यथा तत्र कथं रूपसिद्धिः भवति तत्रापि द्रष्टव्यमस्ति अस्माभिः। यदा पच धातुः अस्ति सर्वेषु, यदा वयं जानीमः, यदा आहत्य 10 गणेषु सर्वे धातवः विभक्ताः। यदा व्याकरण नियमानुसारं, व्याकरण संप्रदायानुसारं, पाणिनेः धातुपाठानुसारं उप 2,000 धातवः सन्ति। उप 2,000 धातवः। 2,000 धातुषु 10 धातूनां 10 गणेषु विभागः कृतः। तत्र प्रक्रिया निमित्तं तस्य स्वरूपं दृष्ट्वा, स्वरूपाधारेण तस्य प्रयोगं दृष्ट्वा, प्रयोगाधारेण पाणिनिना एते 2,000 उप 2,000 धातवः 10 गणेषु विभक्ताः सन्ति। भू एद् भुवादिगणः इति, यदादिगणः इति, जुहोत्यादिगणः इति भवन्तः जानन्ति। तेषु गणेषु विभक्ताः सन्ति। अधिकतया तत्र यदा पश्यामः चेत् 40 to 50% धातवः तु भुवादिगणे एव भवन्ति। अन्य गणेषु विभक्ताः सन्ति। तर्हि तत्र एकैकगणस्य यदा वयं वदामः किञ्चित् ऐडेण्टिटि इति वयं वदामः, परिचयः, तस्य गणस्य परिचयः तस्य विकरणप्रत्ययेन भवति। तत्र धातोः यदा तिङ् प्रत्ययः भवति ततः पूर्वं तत्र कश्चन विकरणप्रत्ययः भवति। यदा एकैकधातोः एकैकप्रत्ययः भवति, तत्र विकरणप्रत्ययः इत्युच्यते। तद् अग्रे यदा समयानुसारं पश्यामः। उदाहरणाय यदा तत्र एवमस्ति, भूधातुः अस्ति, भूधातुः अस्ति चेत्, क्षम्यतां, भुवादिगणः अस्ति, यदा तत्र पश्यामः चेत् तत्र पच इति धातुः अस्ति, तत्र एक विकरणप्रत्ययः आ भवति। यदा शप् इति अस्ति पूर्णरूपेण, परन्तु अ इति तत्र अवशिष्यते। तदनन्तरं पुनः पच इति अ इति भवति चेत् पच इति भवति। पच इति भवति, तद् विकरणप्रत्ययं तु पच इति भवति। तर्हि तदेव धात्वङ्गम् इत्युच्यते, अङ्गम् इत्युच्यते तस्य, यदा अकारः अपि तत्र युक्तः। तर्हि पच इति तत्र उच्यते। पच प्लस् ति, पच प्लस् ति अधिकं ति इति पचति इति रूपं भवति, तिङन्तं भवति। तर्हि पच इति, तर्हि धातोः पुनः विकरणप्रत्ययः, विकरणप्रत्ययोत्तरं तत्र किं भवति, तत्र ति प्रत्ययः भवति। तद् यदा तस्य पुरुषवचनानुसारं तत्र प्रत्ययाः भवन्ति, तद् ति वा भवतु, तः वा भवतु, अन्त्यच्छ इति भवति। तर्हि धातुः अधिकं तिङ् तिङन्तम् इत्युच्यते। धातु अधिकं तिङ् इति तिङन्तशब्दाः तत्र वयं जानीमः। इदानीं वयं किञ्चित् अस्माकं विषयं प्रति गच्छामः। अस्माकं चर्चाविषयः मुख्यतः धातु इति अस्ति। धातोः इति अधिकारे अस्माकं पूर्णप्रकरणं चलति। धातोः इति पाणिनेः अधिकारसूत्रमस्ति। तत्रैव अस्माकं पूर्णविवरणम्, अर्थात् कृतन्तप्रकरणं पूर्णं धातोः इत्यधिकारे भवति। तत्र एवमस्ति, धातवः द्विधा भवन्ति। तत्र एकं तु औपदेशिकाः, अपरं तु सनादिप्रत्ययान्ताः इति। औपदेशिकाः इत्युक्ते पाणिनिना तत्र धातुपाठे उक्ताः धातवः, उपदिष्टाः धातवः औपदेशिकाः इत्युच्यन्ते। यदा भुवादयः, यदा भू एध इत्यादि धातवः औपदेशिकाः धातवः, पाणिनिना उक्ताः, सूचिताः, उपदिष्टाः धातवः इत्यर्थः। तद्विहाय अपरः कश्चन गणः अस्ति, तत्र आरोपितधातुत्वम् इति अस्ति। तत्र एते अपि धातवः इति अन्य व्याकरणनियमानुसारं तत्र निश्चिताः केचन अन्ये धातवः सन्ति। अर्थात् तत्र प्रत्ययः भवन्ति, प्रातिपदिकं भवति, प्रातिपदिकात् प्रत्ययः भवति, प्रत्ययः भूत्वा तदनन्तरं पुनः तत्र आरोपितधातुत्वम् अस्ति। अर्थात् एते अपि धातुसंज्ञाः भवन्ति इति आरोपिताः। तत्र तादृश सनाद्यन्ताः धातवः इति तत्र नियमः। सनाद्यन्ताः धातवः इति तत्र वयं पश्यामः। तत्र एवमस्ति, औपदेशिकाः धातवः के? तत्र यः शब्दः आचार्येण पाणिनिना धातुपाठे पठितः, यश्च क्रियायाः वाचकः, सः धातुः इति कथ्यते। यदा वयं जानीमः, यदा भुवादयः धातवः इति तत्र उक्तमस्ति। भू प्रभृतयः वा सदृशाः इत्युक्ते क्रियावाचकाः इति दर्शयितुम्।
क्रियावाचकाः यदा वा सदृशाः इति अन्यथा भुवादयः धातवः इति पर्याप्तं खलु। वा सदृशः इति किमर्थमस्ति? वा सदृशः इति तत्र एतत् दर्शयितुमस्ति यस्य क्रियावाचकत्वम् अस्ति। ये क्रियावाचकाः भवन्ति ते तत्र किं भवति? धातुसंज्ञाः भवन्ति, तेषां धातुसंज्ञा भवन्ति सर्वे। यदा वा इति विकल्पार्थेपि वा इति अस्ति, विकल्पार्थेपि वा अस्ति, परन्तु सः धातुः नास्ति, तत्र क्रियावाचकत्वम् आवश्यकं। ये भुवादिगणपठिताः भवन्ति, कारणं कदाचित् मिरर् इमेज् इति वयं वदामः, यदा धातुपाठे कश्चन धातुः भवति तादृश एव स्पेल्लिङ्ग् आनुपूर्वी अन्यत्रापि दृश्यते, तर्हि ते अपि धातवः भवन्ति वा इति। यदा यदा वा वा वाति वा गदिगन्धनयोः इति धातु, वा गदिगन्धनयोः इति धातु, तर्हि वा इत्यस्य विकल्पार्थेपि मिरर् इमेज् दृश्यते, वा इति तत्रापि दृश्यते, परन्तु तत्रापि धातुसंज्ञा अस्ति वा? तथा नास्ति। तदर्थमेव तत्र किम् उक्तं? तत्र क्रियावाचकत्वम् इति उक्तं तत्र। तेन कारणेन यदा धातोः विवरणं वयं कुर्मः तर्हि अस्माभिः एतद् वक्तव्यमेव भवति। धातुपाठे पठितः अनन्तरं क्रियायाः वाचकः, ये यस्य क्रियायाः वाचकः सः धातुः इति कथ्यते। यथा पठ इति शब्दः धातुपाठे पठितः, यस्य क्रियायाः वाचकोऽपि, अतः सः धातुः इति कथ्यते। एवमेव के यथा उदाहरणाय भू भवतु, एध भवतु, स्पर्ध भवतु, लिख, पच इत्यादीनामपि धातुसंज्ञा सिद्ध्यति। एते सर्वे धातवः। एते प्रायः अहं पूर्वमेव उक्तवान् 200 धातवः सन्ति। यत् 200 इति एक्साक्ट् तथा नास्ति, तत्र इतस्ततः भवितुमर्हन्ति, एकैक मुद्रणानुसारं कुत्रचित् एवं न्यूनम् अधिकमिति प्रायः, तेन कारणेन प्रायः 200 धातवः सन्ति आहत्य। भवन्तः जानन्तु 200 धातुषु इदानीम् एतस्य वर्गानन्तरं वयम् उपविश्य एकैकः स्वयं किञ्चित् चिन्तयतु, एतेषु कति धातूनाम् अस्माकम् अभ्यासः अस्ति, परिचयः अस्ति इति। धातूनां मायाप्रपञ्चः एषः। यदा अहं वदामि व्याकरणशास्त्रे अद्भुतं नाम तद्धितरूपाणि अनन्तरं कृदन्तरूपाणि, एतत् सर्वदा मोहयन्ति मानवान्। तादृश रूपाणि भवन्ति तत्र, तादृश प्रत्ययाः भवन्ति तत्र। एतद्वयं यदि करगतमस्ति, हस्तगतमस्ति, व्याकरणं सम्पूर्णं हस्तगतमस्ति इति अस्ति। कारणम् एतद्वयं पाणिनेः अत्यन्तं महत्त्वपूर्ण किं वदामः योगदानमस्ति। तद् आहत्य यथा तद्धितप्रत्ययेषु उपदिशतप्रत्ययेषु एवं रूपव्युत्पत्तिसामर्थ्यं भाषायाः तद् पाणिनेः अत्यन्तं महत्त्वपूर्णं योगदानम्। एवमेवम् अत्रापि एवमेवम् अस्ति तत्र। एतद् तेन कारणेन वयं पश्यामः चेत् वयं बहु अत्यल्पान् धातूनेव वयं जानीमः। यदा उदाहरणाय वदामि, गत्यर्थक धातुं वयं पश्यामः। यदा वयं गत्यर्थक कति धातून् वयं जानीमः गच्छति, अटति, व्रजति इत्यादि एक अत्यधिकं गत्वा 5 वा 6 भवन्तः धातुपाठं पश्यन्ति चेत् 40 धातवः सन्ति गत्यर्थक धातवः। 40 गत्यर्थक धातवः सन्ति। वयम् अत्यधिकं महता कष्टेन 5 वा 6 वदामः गत्यर्थक धातूनां विषये। एष एक बहु चिन्तनीयः विषयः धातुपाठस्य अभ्यासः इति। तद् बहु अत्यन्त महत्त्वपूर्णः विषयः। कारणं यदा एकैकस्य अर्थस्यापि तस्य सन्दर्भानुसारं तस्य महत्त्वम् अस्ति। सर्वत्र अटति इति वक्तुं न शक्नुमः, सर्वत्र गच्छति इति न भवति, सर्वत्र व्रजति इति न भवति। तद् सन्दर्भानुसारं योग्यतानुसारं तस्य प्रयोगः भवति। तदर्थमेव वस्तुतः धातुपाठस्य प्रयोगः तद् अत्यन्तं बहु महत्त्वपूर्णः विषयः अस्ति। यदा महाभाष्यस्य पस्पशान्निके वदति तत्र एकः शब्दः अस्ति हम्मति इति शब्दः। हम्म इति प्राच्यमध्यमेषु तत्र गच्छति। हम्मति इत्युक्ते गच्छति इत्यर्थः। यदा हम्मति इति वदति, कमपि उद्दिश्य भवन्तः गत्वा हम्म इति वदति चेत् गच्छ इत्यर्थः। तर्हि हम्म इति वदति चेत् कः
गच्छति इति महत्वपूर्णः विषयः। सो एतत् एतद् हम्म इति शवति इति गतिकर्मणि कुत्रचित् प्रयुज्यते। यदा आर्यावर्ते एवमस्ति, शवति इति शब्दः, शवति इति शब्दः गच्छति इत्यर्थे प्रयुज्यते कुत्रचित्, परन्तु शव इत्युक्ते तत्र मृतशरीरमिति अपरत्र प्रयोगः भवति। तर्हि एवमेवं तत्र शब्दानां प्रयोगे कुत्रचित् कुत्रचित् देशभेदानुसारं तत्र अस्ति इति महाभाष्यं पस्पशान्निकम्। अस्तु नाम अग्रे गच्छामः। सनादिप्रत्ययान्ताः धातवः इति अपरः विषयः। तत्र एवमस्ति, धातूनां यदा औपदेशिकाः धातवः सनाद्यन्तधातवः, तत्र एवमस्ति सन् क्यच् इत्यादयः धनाद्यन्ताः धातवः इति। सन् क्यच् इत्यादयः 12 प्रत्ययाः यदा केभ्यश्चित् शब्देभ्यः उत धातुभ्यः विधीयन्ते तदा तदन्तानामपि धातुसंज्ञा भवति। तद् अग्रे यदा वयं पठामः तत्र वयं द्रष्टुं शक्नुमः। सन् क्यच् इत्यादि 12 प्रत्ययाः भवन्ति, ते भवति उत धातुभ्यः विधीयन्ते, तर्हि तदन्तानामपि तत्र धातुसंज्ञा इति भवति। धातुसंज्ञाः इति उच्यन्ते तत्र। यदा यदा उदाहरणाय तत्र यथा पठ इति शब्दः धातुपाठे विहितः अस्ति, स क्रियायाः वाचकः अपि अस्ति, अतः तस्य धातुसंज्ञा अस्ति। वयम् औपदेशिकाः धातवः इति अंशे वयं दृष्टवन्तः। किन्तु तस्मात् यदा निच् प्रत्ययः भवति, पश्यतु, तर्हि तदा पाठी इति भवति। निच् प्रत्ययः भवति चेत् पाठी इति भवति। पठ धातोः निच् प्रत्ययः भवति चेत् पाठी इति यद् निच् प्रत्ययान्तं सिद्ध्यति तस्य अपि धातुसंज्ञा भवति, तस्यापि धातुसंज्ञा धातोः अपि भवति इति। पुत्रम् आत्मनः इच्छति इति एकम् उदाहरणं। पुत्रम् आत्मनः इच्छति इत्यर्थे यदा पुत्र अम् इति सुबन्तः, पुत्रम् इति अस्ति खलु द्वितीया, तत्र पुत्रम् इति अम् इति प्रत्ययः सुबन्तशब्दः, तस्मात् क्यच् प्रत्ययः भवति। पुत्रम् आत्मनः इच्छति इत्यर्थे क्यच् इति प्रत्ययः भवति। तेन प्रत्ययेन पुत्रीय इति रूपं भवति। पुत्रीय इति रूपं भवति। तत्र पुत्रीय इति रूपं भवति चेत् तत्र किमस्ति, तत्र यत् क्यच् प्रत्ययान्तं सिद्ध्यति तस्यापि धातुसंज्ञा भवति। अर्थात् पुत्रीय इति दृश्यते, पुत्रीय इति यदस्ति सोऽपि धातुः अस्ति, तस्यापि धातुसंज्ञा भवति। तदेव तत्र आरोपितमस्ति। तत्र पुत्रीय इति तत्र धातुसंज्ञा भवति। एते धातवः तु असंख्याः भवन्ति, कारणं सर्वेभ्यः नामरूपेभ्यः सामान्यतः सर्वेभ्यः प्रातिपदिकेभ्यः किं भवितुमर्हति, सुबन्तेभ्यः एते 12 प्रत्ययाः भवितुमर्हन्ति। एते अर्थात् आहत्य भवतामस्ति कोट्यवधि सुबन्तशब्दाः, तेभ्यः सर्वेभ्यः 12 प्रत्ययाः अपि भवितुमर्हन्ति। कुत्रचित् नियमः अस्ति, एतद् एतस्मात् भवति, एतद् एतस्मात् भवति इति। तद् नाम सामान्यतः वयं पश्यामः चेत् तर्हि भवन्तः पश्यन्तु धातूनां संख्या कुत्र भवति गच्छति इति। अर्थात् 1 कोटि शब्दाः भवन्ति चेत् भवन्तः इंटु 12 करोति चेत् 12 कोटि धातवः भवन्ति, धातुसंज्ञाः भवन्ति तत्र। अर्थात् तदेव अहम् उक्तवान्, एतत्तु वस्तुतः समुद्रम् एतदस्ति। अर्थात् परन्तु एतत् सर्वं वयम् एकैकं शब्दं स्वीकृत्य पठितुं न शक्नुमः। तेन कारणेन आचार्यः सामान्यनियमाः अपवादनियमाः इति द्विधा विभज्य सामान्यतः अस्माकं पुरतः प्रतिपाद्यते। अन्यथा किं भवति, प्रतिपदपाठः इति तु न भवति। प्रतिपद वयम् 1 कोटि शब्दानाम् अध्ययनं कृत्वा कदा समापयामः? आहत्य अस्माकं 80-90 पर्यन्तं वयं जीवामः, तदनन्तरं ततः पूर्वमेव बहवः पञ्चर् भवन्ति। तदा 90 इति बहु अभवत्, तदा उत्थाप्य केनापि हस्तेन स्वीकृत्य गन्तव्यं भवति। तस्मिन् कालेपि इदानीं मम 1 कोटि मध्ये 50 लक्षम् अवशिष्येत। तेन कारणेन तत्र महाभाष्ये उक्तं बृहस्पतिरिन्द्राय दिव्यं वर्षसहस्रं शब्दान् प्रोवाच इति। अर्थात् प्रतिपदपाठः पाठयति बृहस्पतिः, पठति इन्द्रः, दिव्यं वर्षसहस्रम् अर्थात् देवानां वर्षसहस्रम् उपविश्य तत्र पाठनं पाठयति बृहस्पतिः, अहं नास्मि, अनन्तरं पठति इन्द्रः, यतो द्वौ अपि समर्थौ। तर्हि दिव्यं वर्षसहस्रं
तथापि प्रतिपदपाठस्य अन्तं न जगाम इति वदति। तेन कारणेन प्रतिपदपाठः इति तु अत्र न भवति। तेन कारणेन पाणिनिना सामान्यनियमाः अपवादनियमाः इति कृताः। यदा अकारान्त पुल्लिङ्गशब्दं दत्वा सर्व अकारान्त पुल्लिङ्गशब्दानाम् एवं प्रक्रिया भवति। इकारान्त शब्दं दत्वा एवं सर्वेषाम् इकारान्तानाम् एवं भवति। तत्र एतस्य एवं भवति इति अपवादनियमः अपि उच्यते। सो सामान्य अपवादनियमेन अस्माकं शास्त्रम् अग्रे चलति। तेन एतद् दृष्ट्वा भवता चिन्ता न करणीया। इदानीं कृतन्तप्रकरणम् इत्युक्ते एषः 12 कोटिशब्दानाम् इदानीं परिचयं कारयति अत्र इति तथा नास्ति। तदर्थमेव व्याकरणम् इति सरलोपायः। पश्यामः, एते सनाद्यन्तः धातवः इति उक्तवान्। तद् वस्तुतः 12 धातवः के इति अत्र दर्शितमस्ति। सनादयः प्रत्ययाः, एते प्रत्ययाः भवन्ति। सन् इति आरम्भः भवति इति कृत्वा सनादि इति उच्यते। सन् आदौ यस्य इति यस्य गणस्य तर्हि सन् इति। तत्र के प्रत्ययाः भवन्ति पश्यामः वयं। सन् इति अस्ति, क्यच् अस्ति, काम्यच् अस्ति, हिम् अस्ति, क्यश् अस्ति। तदनन्तरं पुनः किं किम् अस्ति तत्र निङ् अस्ति, यङ्, निच्छ, यक्क, आय, निङ्, क्विप् इति एते शब्दाः भवन्ति। तत्र एते 12 प्रत्ययाः भवन्ति। एते प्रत्ययाः सुबन्तशब्देभ्यः भवन्ति। सुबन्तशब्देभ्यः भवन्ति। सुबन्तशब्देभ्यः एते प्रत्ययाः भवन्ति चेत् तेषामपि सनाद्यन्तो धातवः इति तत्र नियमः। तदाधारेण तत्र धातुसंज्ञा भवति। धातुसंज्ञा भवति इति एते 12 प्रत्ययाः। एतत् अत्यन्तं महत्त्वपूर्णप्रत्ययाः भवन्ति। एतस्य अभ्यासः करणीयः अस्ति वस्तुतः। प्रत्ययः इति उच्यते। सफिक्स् इति इंग्लिश भाषायां वदति। प्रत्ययः इति प्रत्याययन्ति अर्थम्, अर्थस्य बोधनं करोति। अर्थात् कस्मिन् कस्मिन् अर्थे, कस्मिन् कारके, कस्मिन् इति सर्वविध प्रत्यायनं तत्र भवति, बोधनं तत्र भवति। तत्र प्रत्याययन्ति अर्थम् इति प्रत्ययाः। तत्र प्रत्ययः इति सूत्रमस्ति एकम्। अष्टाध्याय्याः तृतीयाध्यायस्य तत्र 1.1 इति सूत्रं प्रत्ययः इति सूत्रं वर्तते। तत्र प्रत्ययः इति सूत्रस्य अधिकारे ये शब्दाः पठिताः तेषां प्रत्ययः इति नामकरणं। तत्र कश्चन अधिकारः, तस्मिन् अधिकारे ये शब्दाः भवन्ति ते सर्वे वस्तुतः प्रत्ययः इति उच्यन्ते। तत्र प्रत्ययः अनन्तरं परश्च इति अस्ति। तत्र एतस्य सूत्रस्य अधिकारः तृतीयाध्याये, चतुर्थाध्याये, पञ्चमाध्याये च वर्तते। तत्रैव कृतन्तप्रकरणं भवति, तद्धितप्रकरणं भवति। एतत् सर्वं तत्रैव तृतीय, चतुर्थ, पञ्चमाध्याये एतस्य किं भवति अधिकारः भवति। तत्र तृतीयाध्यायः, चतुर्थाध्यायः, पञ्चमाध्यायः, अष्टाध्याय्याः प्रत्ययाध्यायाः इति कथ्यन्ते। तेन कारणेन तत्र तृतीयाध्यायः अपि भवति, चतुर्थाध्यायः अपि भवति, पञ्चमाध्यायः अपि भवति। भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति। अष्टाध्यायीं स्वीकृत्य ये दृष्टवन्तः योग्यम्, अन्ये ये न दृष्टवन्तः ते अष्टाध्यायी अपि आन्लैन् मध्ये प्राप्नोति। तत्र भवन्तः डौन्लोड् कर्तुं शक्नुवन्ति, एकवारं तद् द्रष्टुं शक्नुवन्ति। तृतीयाध्यायः, चतुर्थाध्यायः, अनन्तरं पञ्चमाध्यायः च प्रत्ययाध्यायाः इति तत्र कथ्यन्ते। तत्र एते सर्वे प्रत्ययाः भवन्ति। इदानीं वयम् अग्रे गच्छामः। धातुभ्यः विधीयमानाः प्रत्ययाः, अर्थात् धातवः भवन्ति खलु, तेभ्यः धातुभ्यः के प्रत्ययाः विधीयन्ते इति अस्ति। तिङ् प्रत्ययाः विधीयन्ते। तदनन्तरं कृतः इति कृत् प्रत्ययाः। धातोः विकरणप्रत्ययाः भवन्ति। अहमुक्तवान् पूर्वं, सर्वधातुभ्यः विकरणप्रत्ययाः भवन्ति। तद्गणानुसारं कश्चन तत्र विकरणप्रत्ययः भवति। तदनन्तरं धातुप्रत्ययाः अपि भवन्ति। तत्र धातुप्रत्ययाः अपि तत्र विधीयन्ते। तत्र प्रत्ययाः, इदानीं प्रत्ययानां विषये वयं पश्यामः। कारण एतत् कृतन्तप्रकरणस्य आरम्भे अस्माभिः एतत् अत्यन्तं महत्त्वपूर्णम् अस्ति। प्रत्ययाः द्विधा भवन्ति। तत्र अत्र यदा कृत् विषयक अथवा तिङ् विषयक प्रत्ययाः द्विधा भवन्ति। तत्र किमस्ति, सार्वधातुकम् इति, अनन्तरम् आर्धधातुकम् इति पारिभाषिकशब्दाः भवन्ति। एते
तस्य कृते नियमाः अपि भवन्ति, तद् वयम् अग्रे पश्यामः। तत्र कारण सार्वधातुक प्रत्ययाः अपि भवन्ति, आर्धधातुक प्रत्ययाः अपि भवन्ति। सार्वधातुक प्रत्ययाः भवन्ति चेत् तत्र नियमाः भिन्नाः भवन्ति, आर्धधातुक प्रत्ययाः भवन्ति चेत् तत्र नियमाः भिन्नाः भवन्ति। तर्हि स्वाभाविकं भवतां मनसि संशयः भवति, के सार्वधातुकाः के आर्धधातुकाः इति भवति। तत् सरलम्, अत्यन्तं सरलमस्ति, बहु कठिनं किमपि नास्ति। ये प्रत्ययाः यदा तिङ् प्रत्ययाः भवन्ति, तिङ् प्रत्ययाः सर्वे सार्वधातुकाः, तिङ् प्रत्ययाः सर्वे सार्वधातुकाः भवन्ति। तदनन्तरं यस्मिन् प्रत्यये षकारः इत् भवति, यस्मिन् प्रत्यये षकारः इत् भवति, इत्संज्ञकः भवति, ते अपि तत्र सार्वधातुकाः भवन्ति। यदा उदाहरणाय वयं जानीमः, तत्र शत्रुप्रत्ययः अस्ति, शत्रुप्रत्ययः अस्ति चेत् तत्र षकारः इत् भवति, षकारः इत् भवति, षकारः इत् भवति चेत् सः शत्रुप्रत्ययः षित् अस्ति। शानच् इति प्रत्ययः, शानच् इति प्रत्ययः, शानच् इति प्रत्ययेपि वयं जानीमः, तत्र षकारः इत् भवति, षकारः इत् भवति। तत्र केवलं यदा शत्रुप्रत्यये वयं जानीमः षकारः इत् भवति, आ तृ इति भवति, अनन्तरं ऋकारस्यापि इत् भवति, अत् इति अवशिष्यते। तत्र वस्तुतः इत्संज्ञकवर्णानां तत्र अपरनाम अस्ति अनुबन्धाः इति। तत्र अनुबन्धः, इत्संज्ञकवर्णः अनुबन्धः, तत्र अनुबन्धलोपः भवति, अर्थात् इत्संज्ञकवर्णानां लोपः भवति। अनुबन्धलोपे यदा शत्रु इति प्रत्ययः, शत्रु इति प्रत्यये अनुबन्धलोपे अत् इति अवशिष्यते। शानच् इति प्रत्ययः अनुबन्धलोपे आन इति अवशिष्यते। तर्हि एते सर्वे कृत् प्रत्ययाः। तत्र एवमस्ति, तर्हि षकारः इत् भवति इति कृत्वा अयं प्रत्ययः षित् प्रत्ययः, षित् प्रत्ययः भवति, षित् प्रत्ययः भवति इति कृत्वा तस्य सार्वधातुकसंज्ञा अस्ति। तिङ् षित् सार्वधातुकम् इति तत्र नियमः। तिङ् षित् सार्वधातुकम् इति तस्य नियमः। यदा धातोः इति अधिकारे उक्ताः तिङ् अनन्तरं षित्, षितः च प्रत्ययाः सार्वधातुकसंज्ञकाः भवन्ति। तर्हि तिङः इति 18 तिङ् प्रत्ययाः, षितः इति षकारः इति यस्य सः इति षित्, षकारः इति यस्य सः इति षित् भवति। तर्हि तत्र ते भवन्ति यथा शतृ, शानच् इत्यादयः। तदनन्तरम् आर्धधातुकप्रत्ययाः, आर्धधातुकसंज्ञकाः प्रत्ययाः ते के भवन्ति। एतद् अत्यन्तं महत्त्वपूर्णमस्ति, कारणम् अस्माभिः कृतन्तप्रकरणे यथेष्टं भिन्नभिन्नं भवति। सार्वधातुकप्रत्ययाः अपि तत्र भवन्ति, आर्धधातुकप्रत्ययाः अपि भवन्ति। तर्हि एतस्य बेस् नियमः अस्माभिः शास्त्रप्रवेशात् पूर्वं, वस्तुतः एषः अपि शास्त्रविषयः, परन्तु अस्माकं निर्धारितविषयप्रवेशात् पूर्वम् एतद् अस्माभिः ज्ञातव्यम्। आर्धधातुकसंज्ञकाः प्रत्ययाः, आर्धधातुकसंज्ञकाः प्रत्ययाः इत्युक्ते धातोः इति अधिकारे विहिताः तिङ् भिन्नाः वा षित् भिन्नाः ये प्रत्ययाः सन्ति तेषाम् आर्धधातुकसंज्ञा भवति। तत्र सरलमस्ति। तत्र किमस्ति, अत्र धातोः इति अधिकारः भवति, तत्र किं भवति, तिङ् भिन्नाः अनन्तरं षित् भिन्नाः, तिङ् न भवति, अनन्तरं षित् अपि न, अन्ये यदा पूर्वं तिङ् षित् सार्वधातुकम् इति उक्तं, तद्विहाय अन्ये सर्वं यदस्ति तस्य अन्ये ये सर्वे प्रत्ययाः भवन्ति, ते सर्वे प्रत्ययाः किं भवति, तेषाम् आर्धधातुकसंज्ञा भवति, ते सर्वे आर्धधातुकाः इत्युच्यन्ते। कव्यत्, अनीयर्, क्ता, क्तवतु, त्वा, ल्यप्, तुमुन् इत्येतादयः सामान्यतः 15 प्रत्ययाः भवन्ति। ते सर्वे वस्तुतः सार्वधातुक आर्धधातुक प्रत्ययाः इति उच्यन्ते। किमस्ति तत्र पश्यतु, तव्यत्, अनीयर्, एतत् सर्वं कृत् प्रत्ययाः। तव्यत्, अनीयर्, क्तवतु, त्वा, ल्यप्, तुमुन् इत्येतादयः। तर्हि एते सर्वे वस्तुतः किं भवति, प्रायः तत्र 115 कृत् प्रत्ययाः आर्धधातुकसंज्ञकाः भवन्ति इति। लिट्, आशीर्लिङ् इति केचन लकाराः अपि आर्धधातुकसंज्ञकाः भवन्ति। सः विषयः इदानीम् अस्माकं चर्चा विषयः नास्ति इति कृत्वा अहं तत् पार्श्वे स्थापयामि।
तत्रापि एवमस्ति। तत्र सार्वधातुकलकाराः अपि भवन्ति, आर्धधातुकलकाराः अपि भवन्ति। तद् सः विषयः भिन्नः, तद् तिङन्तप्रकरणस्य विषयः। अहं तस्मिन् विषये इदानीं प्रवेशं न करोमि। संज्ञाप्रयोजनं तर्हि प्रश्नः एषः भवत्येव स्वाभाविकम्। अरे अस्मान् पीडयितुं भवान् किमर्थम् एवं सार्वधातुकमिति वदति, अर्धधातुकमिति वदति, तेन किं प्रयोजनमस्ति? प्रातःकाले प्रातःकाले भवान् उत्थाप्य सार्वधातुकम् अर्धधातुकम् इत्यादिकं वदति, तर्हि तेन कः लाभः कः इति एकः महत्त्वपूर्णः प्रश्नः अस्ति एव। तर्हि तस्य उत्तरम् एतत्, किं संज्ञाप्रयोजनं। संज्ञाप्रयोजनमस्ति। संज्ञायाः एकैकस्यापि तत्र सार्वधातुकसंज्ञकानामपि अर्धधातुकसंज्ञकानामपि तत्र भिन्नभिन्नकार्याणि भवन्ति, विधयः भवन्ति। यदि कश्चन सार्वधातुकसंज्ञः भवति उत आर्धधातुकसंज्ञकः भवति, प्रत्ययः परे भवति, तर्हि किं भवति? तत्र एकैकस्य कश्चन नियमः अस्ति। यदा तत्र सार्वधातुकसंज्ञकः उत आर्धधातुकसंज्ञकः प्रत्ययः परे भवति, तर्हि किं भवति? तत्र कुत्रचित् सार्वधातुक अर्धधातुकयोः समानः नियमः, कुत्रचित् केवल सार्वधातुकानाम् एकः नियमः, आर्धधातुकानाम् अपरः नियमः। यदा यदा वयं पश्यामः सार्वधातुक अर्धधातुकयोः इति कश्चन नियमः, तत्र किं भवति? सार्वधातुकप्रत्ययः वा भवतु परे अथवा अर्धधातुकप्रत्ययः वा परे भवतु, पश्यतु अत्र किं भवति इति। तत्र एकः विषयः, एतत् बेस् नियमः, तेन किं भवति? कृतन्तप्रकरणं पठितुम् अत्यन्तं सरलं भवति। अग्रे सूत्रपठनसमये इगन्तस्य अङ्कस्य गुणः भवति इति एकः नियमः। इगन्तस्य अङ्कस्य गुणः भवति यदा सार्वधातुक अर्धधातुकयोः इति तत्र सूत्रमस्ति। तदनुसारं तत्र किं भवति? इकारान्तस्य अङ्कस्य, इकन्तस्य इति इ उ ऋ लृ, तत्र इकन्तस्य इति इकारान्तस्य अङ्कस्य ए इति आदेशः भवति। यदा सार्वधातुकप्रत्ययः परे भवति, अन्यथा आर्धधातुकप्रत्ययः भवति चेत् अङ्कस्य गुणः भवति। यदा उदाहरणं पश्यतु, यथा चि इति धातु, चि इति धातोः तव्य इति प्रत्ययः, अयं कृत् प्रत्ययः। चि इति धातु तव्य इति प्रत्ययः। भवन्तः जानन्ति तव्य इति कः, कीदृशः प्रत्ययः भवति? तव्य इति आर्धधातुकः भवति, तव्य इति आर्धधातुकः भवति खलु, कारणं तत्र तिङ् अपि नास्ति, तत् षित् अपि नास्ति, तेन कारणेन तव्य इति आर्धधातुकः। तर्हि चि इति तत्र इकारः अङ्गं भवति, इकारः अङ्गं, यस्मात् प्रत्ययविधि तदादि तदादेः इति तदादि प्रत्ययाङ्गम् इति उक्तं। तर्हि यस्मात् प्रत्ययविधि भवति तद् वस्तुतः चि इति, तस्मात् तव्य इति प्रत्ययः। तर्हि चि इति तस्य चि इत्यस्य अङ्गसंज्ञा। तर्हि तत्र चि इत्यस्य इकारस्य तत्र किं भवति? गुणः भवति। गुणः इत्युक्ते एकारादेशः भवति। अत्र एकारादेशः भवति चेत् चेतव्य इति रूपं भवति। तद् सर्वदा आर्धधातुकप्रत्ययः परे अस्ति। पुनः अग्रिमं पश्यतु, तत्र इतोपि उदाहरणम्, उकारान्तस्य उदाहरणं दत्तम्। उकारान्तधातु, तत्र श्रु इति धातु, श्रु इति धातु तस्मात् तव्यप्रत्ययः भवति। श्रु इति धातोः तव्यप्रत्ययः भवति चेत् श्रु इति उकारस्य ओकारादेशः भवति, गुणः भवति। श्रु इति श्रो इति भवति, तर्हि श्रोतव्य इति तत्र प्रातिपदिकं भवति, श्रोतव्य। ऋकारान्तशब्दः इति पश्यतु, ऋकारान्तशब्दः, ऋकारान्तशब्दस्य एवं भवति अङ्कस्य ऋ इति भवति चेत् कृ, उदाहरणं कृ इति धातु, कृ धातु भवति चेत् तस्मात् तव्यप्रत्ययः भवति। तव्यप्रत्ययः भवति चेत् अर् इति आदेशः भवति, अर् इति आदेशः भवति। तत्र यथा कृ इति तव्य इति कर्तव्य इति भवति, अर् इति आदेशः यथा कृ कर् इति भवति, तथा कर्तव्य इति रूपं भवति। वस्तुतः एतानि रूपाणि, एतेषां प्रक्रिया वस्तुतः कृतन्तप्रकरणे भवति। केन सूत्रेण एतद् भवति, केन सूत्रेण तव्यप्रत्ययः भवति, केन सूत्रेण तत्र अरि इति भवति, एतत् सर्वम् अस्माभिः शास्त्रे पठनीयमस्ति, अस्माकं पठनविषयः। एतत् केवलं भूमिका, एषा भूमिका अस्ति, एषा तु अस्माकं मुख्यपठनविषयः नास्ति। यदा अपरमस्ति पुगन्धलघुपथस्य इति कश्चन नियमः अस्ति। तदनुसारं लघुपथगुणः भवति। तत्र यस्य धातोः तत्र उपधा इति भवति, अलोन्त्यात् पूर्व उपधा इति नियमः। अन्तिम अल् भवति, अन्तिमवर्णः, यदि अन्तिमवर्णः धातोः भवति तस्य पूर्ववर्णः उपधा,
तस्मिन् स्थाने यदि तत्र किं भवति ह्रस्वस्य इकारस्य किं भवति एकारादेशः भवति। यदा उदाहरणाय लिख इति धातु, लिख इति धातु तत्र पश्यतु अन्तिमवर्णः खकारः, तत्पूर्वतनवर्णः इकारः, तर्हि उपधा इकारः, अन्तिमवर्णस्य पूर्ववर्णः उपधा। तर्हि लिख इति धातु तस्य खकारात् पूर्ववर्णः इकारः, इकारः तस्य इकारस्य स्थाने एकारादेशः भवति, एकारः भवति। तदेव लघुपथगुणः इत्युच्यते। तत्र लि इति लघुवर्णः तस्मात् तत्र उपधायाम् अस्ति, तस्य गुणः भवति, तर्हि किं भवति लेखितव्य इति एकारः भवति। लि इति इकारः तस्य गुणे लेखितव्य इति रूपं भवति। एवमेव तत्र ह्रस्वस्य उकारस्य किं भवति ओ इति आदेशः भवति, ओ इति भवति गुणः भवति। यथा बुध इति धातुः भवति, बुध इति धातुः भवति चेत् तस्मात् तत्र किं भवति तत्र तव्य इति भवति, तत्र बोद्धव्य इति भवति। बु उकारः उ स्थाने ओ भवति, तर्हि बोद्धव्य इति रूपं भवति। ह्रस्वस्य ऋकारस्य स्थाने अर भवति। यदा वयं जानीमः व्रत इति धातु, व्रत धातु तस्मात् यदि तव्य प्रत्ययः क्रियते, व्रत धातोः तव्य प्रत्यये कृते तत्र किं भवति वर्तितव्य इति रूपं भवति, वर्तितव्य इति तत्र रूपं भवति। तर्हि तत्र गुणः भवति, गुणः भवति चेत् ऋकारस्य गुणः भवति चेत् वयं जानीमः तत्र अरि इति भवति। अपरं यदि प्रत्ययः यदि कित् अस्ति, अर्थात् प्रत्यये ककारः इत् भवति अथवा प्रत्यये नकारः इत् भवति इति चिन्तयतु। अर्थात् कुत्रचित् यदा क्तप् प्रत्ययः, क्तवतु प्रत्ययः, एते सर्वे कृत् प्रत्ययाः, क्तप् प्रत्ययः, क्तवतु प्रत्ययः, तत्र कित् अस्ति। अनन्तरम् एवमेवं ङित् प्रत्ययाः अपि भवन्ति, तदग्रे वयं पश्यामः। ङित् प्रत्ययाः अपि भवन्ति कुत्रचित्। तर्हि ये प्रत्ययाः भवन्ति चेत् तत्र किं भवति, तत्र गुणनिषेधः भवति। तत्र गुणः न किङ् इति च इति तत्र नियमः भवति। तत्र सूत्राणां विषये अहम् अनन्तरं विवरणं करिष्यामि, यदा वयं पुस्तकस्य आरम्भं कुर्मः तदा। गुणनिषेधः भवति तत्र। यदा उदाहरणाय वयं पश्यामः चि चिञ्जचयने, चिञ्जचयने इति धातु, चि इति प्रत्ययः, चि इति प्रत्यये चि इति धातुः, तस्मात् क्तप् प्रत्ययः, क्तप् प्रत्यये क त इति अस्ति खलु, ककारः अपि अस्ति, तकारः अपि अस्ति, अकारः अपि अस्ति। तर्हि ककारः तत्र इत् भवति, अनुबन्धः अस्ति। ककारः इत् भवति चेत् कित् इति सः प्रत्ययः कित् प्रत्ययः। यदि कित् प्रत्ययः भवति चेत् पूर्वम् अस्माभिः किं दृष्टमासीत्, यदि चि प्रत्ययः भवति चेत् तत्र चि इति भवति चेत् वयं दृष्टवन्तः, तत्र पश्यतु चि इति भवति चेत् चे इति भवति स्म, चेतव्य इति आसीत्। किमर्थं, तत्र कित् नास्ति, तत्र यः प्रत्ययः कित् नास्ति, परन्तु अत्र वयम् आगच्छामः तत्र इत् भवति, चि इति भवति चेत् कदा इति कित् अस्ति, तेन कारणेन तत्र गुणः न भवति, तत्र गुणनिषेधः, तत्र गुणनिषेधः भवति, गुणनिषेधः। तेन किं भवति, चितः इति रूपं भवति, तत्र चेतः इति रूपं न भवति। यदा चितव्य चेतव्य, परन्तु चिक्त चेत इति न भवति, चित इति भवति। लघुपथगुणनिषेधः अपि भवति, पूर्वं मया उक्तं तत्र लघुपथगुणनिषेधः। लघुपथ अस्ति लिख, लिख धातोः वयं दृष्टवन्तः लेखितव्यम् इति वयं दृष्टवन्तः, परन्तु अत्र तथा न भवति। अत्र लिख धातोः क्त्वा इति प्रत्ययः, क्त्वा, क्त्वा इति प्रत्ययः कित् अस्ति, क्त्वा इति प्रत्ययः कित् अस्ति, क्त्वा इति प्रत्ययः कित् अस्ति इति कृत्वा तत्र किं भवति, तत्र लिखत्वा लिखित्वा इति रूपं भवति, तत्र लेखित्वा इति रूपं तु न। एवं सम्प्रसारणं भवति। सम्प्रसारणम् इति वयं जानीमः, इको यणचि इति सूत्रं वयं पठितवन्तः। इकः स्थाने यण् भवति, इ उ ऋ एतेषां वर्णानां स्थाने य व र ल इति आदेशाः भवन्ति। तस्य विपरीतप्रवृत्ति य व र ल इत्येतेषां शब्दानां स्थाने, वर्णानां स्थाने इ उ ऋ इति भवति चेत् सम्प्रसारणम् इत्युच्यते। यदा यकारस्य स्थाने इकारः, तदनन्तरं र इत्यस्य स्थाने ऋकारः, एवं तत्र यकारस्य स्थाने इक इ इत्यादेशः भवति। तत्र यदि कित् भवति, यदा यज्, यज् धातु, यज् धातोः तत्र यक् इति प्रत्ययः, यज् धातु
यज् धातोः यक् इति प्रत्ययः आगतः। यज् धातोः यक् प्रत्ययः भवति चेत् तत्र किं भवति, तत्र यः यकारः अस्ति तस्य स्थाने इकारादेशः भवति। यदा सम्प्रसारणं भवति, सम्प्रसारणं भवति चेत् इ इति भवति। तर्हि यज् प्लस् यक् इज्य इति भवति। वकारस्य स्थाने उ इत्यादेशः भवति। वकारस्य स्थाने उ इति आदेशः भवति। तर्हि तत्र किं भवति, वच इति अस्ति, वच इत्यस्य स्थाने उच्य इति रूपं भवति, व इति उ भवति। रेभस्य स्थाने ऋ इति आदेशः भवति, रेभस्य स्थाने ऋ इति आदेशः भवति। तर्हि तत्र पश्यतु, प्रच्छ इति अस्ति, प्रच्छ इत्यस्य यक् इति आदेशः क्रियते। तर्हि किं भवति, प्र इत्यस्य स्थाने यः रेफः अस्ति तस्य स्थाने ऋ इति आदेशः भवति। एवं पृच्छ्य इति भवति। इति एतत् सर्वं कित् ङित् इति तत्र प्रत्ययः भवति, कित् प्रत्ययः भवति अथवा ङित् प्रत्ययः भवति चेत् एषः नियमः भवति। तत्र एतत् अस्माभिः अग्रे ज्ञातव्यम् अस्ति। अहं पश्यामि इदानीं वयम् अत्र